देवी नारायणीयं दशकं 22। श्रियपतिर्गोमलमूत्रगन्धिनी अस्तप्रभो गोपकुले विषण्णः कृष्णाभिदो वत्सबकादिभीतो रुदन् सदा देवि निनाय बाल्यं हैयङ्गवीनं मतितं पयश्च गोपीर्विलज्य सततं ययाचे स चाम्बया घोरसचौर्यचुञ्चुः उलूकले पाशवरेण बद्धः वनेषु भीमातपशुष्कगात्रो गाश्चारयन् कण्टकविद्धपादः वन्यामुपायी फलमूलभक्षी दिने दिने ग्लानिमवाप कृष्णः दैवेन मुक्तः स च गोपदास्याद् अक्रूरनीतो मथुरां प्रविष्टः कंसं निहत्यापि हताभिलाषः तत्रोग्रसेनस्य बभूव दासः दृष्ट्वा जरासन्धचमूं भयेन स बन्धुमित्रो मथुरां विहाय धावन् कथञ्चित् बहुदुर्गमार्तः सद्वारकाद्वीपपुरं विवेश स रुक्मिणीं जाम्बवतीं च भामां कन्यास्तथा द्व्यष्टसहस्रमन्याः समुद्वहन् सस्मितनर्मलापः क्रीडामृगोऽभूत् सततं वधूनां सदस्युवृत्ति त्रिदिवाजहार भामानियुक्तः सुरपारिजातं सत्या च तं गोवृषवत्सरोषं बद्ध्वा तरौ दुर्वचसाभ्यषिञ्चत् श्रीनारदायातिरेतया स दत्तोदमुक्तो मुनिना च नीतः ततस्तयास्मै कनकं प्रदाय पुनर्गृहीतस्त्रपयापमौनम् सूतिगृहाद् भीष्मकजासुते स प्रद्युम्ननाम्नीश्वरिशंवरेण हृदे शिशौ निर्मतिताभिमान उच्चैरुदं स्वां शरणं प्रपन्नः पुत्रार्जनीं जाम्बवतीम् अपुत्रां सतोषयिष्यन् उपमन्युशिष्यः मुण्डी च दण्डी च शिवस्य शैले मन्त्रं जपन् घोरतपश्चकार वरेण भर्गस्य दशात्मजान् सा प्रासूत सर्वा दयिताश्च शौरेः तथैव लब्ध्वा स सुतायुतानि सुखं न लेभे निजकर्मदोषात् शापादृशीणां धृतराष्ट्रपत्न्या च अन्योन्यवैरेण कृताः वेषु सर्वे हताहन्तकुलं यदूनां महत्प्रदग्धं वनमग्निनेव व्यादेषु विद्धो मृतिमापकृष्णः कुशस्थली चाब्धिजलाप्लुताभूत् हाजक्रिरेदस्युभिरेण स अष्टावक्रस्य शापेन यदुस्त्रियश्च एवं हरिः कर्मफलान्यभुङ्क्त न कोऽपि मुच्येत च कर्मबन्धात् दुःखं त्वभक्तस्य सुदुःसहं स्यात् भक्तस्य ते तत् सुसहं भवेच्छ जानास्यहं ते पदयोरभक्तः भक्तो नु किं वेति न चैव जाने त्वं सर्वशक्ता कुरु मां सुशक्तं सर्वत्र भूयोऽपि शिवे नमस्ते। कृष्णाय वासुदेवाय देवकी नन्दनाय च नन्दगोपकुमाराय गोविन्दाय नमो नमः। सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय। देवी नारायणीयं दशकं 23।
रम्भस्य पुत्रो महिषासुरप्राक् तीव्रैस्तपोभिर्दृहिणात् प्रसन्नात् अवध्यतां पुंभिरवाप्य दृष्टो न मे मृतिः स्यात् इति च व्यचिन्तित् सचिक्षुरादैरसुरैः समेतः शक्रादिदेवान् युधि पद्मजं च रुद्रं च विष्णुं च विजित्य नाके वसन्बलाद् यज्ञहविर्जहार चिरं वृषं दैत्यनिपीडितास्ते देवा समं पद्मजशङ्कराभ्यां हरिं समेत्यासुरदौष्ट्यमूचुः त्वां संस्मरन् देवि मुरारिराह सुरा वयं तेन रणे अतिघोरे पराजिता दैत्यवरो बलिष्ठः मत्तो भृशं पुंभिरवध्यभावात् ननः स्त्रियो युद्धविचक्षणाश्च तेजोभिरेका भवतीह नश्चेत् सैवासुरान् भीमबलान् निहन्त यथा भवेत्येतदरं तथैव सम्प्रार्थयामो वतु नो महेशी एवं हरौ वक्तरि पद्मजातात् तेजो भवद्राजसरक्तवर्णं शिवादभूत्तामसरौप्यवर्णं नीलप्रभं सात्विकमच्युताच्च तेजांस्य भुवन् विविधानि शक्रमुखामरेभ्यो मिषतोऽखिलस्य संयोगतस्तानि अचिरेण मातः स्त्रीरूपमष्टादशहस्तमापुः तत्तु त्वमसि शुभदे महालक्ष्म्याख्या जगन्मोहन मोहनाङ्गी त्वं ह्येव भक्ता भयदानदक्ष भक्तद्रुहाम्बीतिकरी च देवी सद्यस्त्वमुच्चैश्च कृशे अट्टहासं सुरा प्रहृष्टा वसुधा च कम्पे चुक्षोभसिन्धुर्गिरयो विचेलुः दैत्यश्च मत्तो महिषश्चुकोप त्वां सुन्दरीं चारमुखात् स दैत्यः विज्ञाय कामी विससर्ज दूतं सचेश्वरीं दैत्यगुणान् प्रभक्त त्वां नेतु कामो विफलोद्यमोऽभूत् प्रलोभनैस्त्वाम् अतदेव शक्तिं ज्ञात्वापि वाक्यैरनुनेतु कामः एकैकशः प्रेषयति स्म दूतान् त्वां कामिनीं कर्तुमिमे न शेकुः अवेहि मां पुच्छविषाणहीनं भारं वहन्तं महिषं द्विपादं हिंसन्ति मां स्वार्थिजनास्त्वमेव रक्षाकरी मे शुभदे नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते। जय आदिपराशक्ति की जय। देवी नारायणीयं दशकं 24। देवी त्वया बाष्कलदुर्मखादे दैत्येषु वीरेषु रणे हतेषु सद्वाक्यतस्त्वाम् अनुनेतु कामः मोघप्रयत्नो महिषश्चुकोप त्वां कामरूपकुरपुच्छशृङ्गैः नानास्त्रशस्त्रैश्च भृशं प्रकर्ता गर्जन् विनिर्दन् प्रकसन् धरित्रीं प्रकम्पयंश्चासुरराड्युयोध जपारुणाक्षी मधुपानतुष्टा त्वं चारिणारेर्महिषस्य कण्ठं
छित्त्वा शिरो भूमितले निपात्य रणाङ्गणास्ता विबुधैस्तुता भूः मातस्त्वया नो विपदो निरस्त अशक्यमन्यैरिदमद्भुताङ्गी ब्रह्माण्डसर्गस्थितिनाशकर्त्रीं कस्त्वां जयेत् केन कथं कुतो वा विद्यास्वरूपासि महेशि यस्मिन् स वै परेषां सुखदः कविश्च त्वं वर्तसे यत्र सदापि अविद्यास्वरूपिणी स त्वधमपशु स्यात् कृपाकटाक्षास्तव देवि यस्मिन् पतन्ति तस्यात्मजवित्तदाराः यच्छन्ति सौख्यं न पतन्ति यस्मिन् त एव दुःखं दततोऽस्य नूनम् पश्याम नित्यं तव रूपमेतत् कथाश्च नामानि च कीर्तयामः नमाम मूर्ध्ना पदपङ्कजे ते स्मराम कारुण्यमहाप्रवाहम् त्वमेव मातासि दिवौकसाम्नः नान्या द्वितीया हितदानदक्षा अन्ये सुता वा तव सन्ति नो वा न रक्षिता नस्त्वदृते महेशी क्व त्वं वयं क्वेति विचिन्त्य सर्वं क्षमस्व नो देवि अपराधजालं यदा यदा नो विपदो भवन्ति तदा तदा पालय पालयास्मान् हितेस्तु वत्सु त्रिदशेषु सद्यः कृपाश्रुनेत्रैव तिरोदधात ततो जगद्देवि विभूतिपूर्णं बभूव धर्मिष्ठसमस्तजीवम् त्वां संस्मरेयं न च वा स्मरेयं विपत्सु मा विस्मर मां विमूढं रुदन् बिडालार्भगवन्न किञ्चित् शक्नोमि कर्तुं शुभदे नमस्ते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते अयि गिरिनन्दिनि नन्दितमेदिनि विश्वविनोदिनि नन्दनुते गिरिवरविन्द्यशिरोधिनि वासिनि विष्णुविलासिनि जिष्णुनुते भगवति हेसितिकण्ठकुटुम्बिनि भूरि कुटुम्बिनि भूरि कृते जय जय हे महिषासुरमर्दिनि रम्यकभर्दिनि शैलसुते जय आदिपराशक्ति की जय। देवी नारायणीयं दशकं 25। अतामरशत्रुविनाशतृप्ताः चिराय भक्त्या भवतीं भजन्तः मल्डीभवद्भक्तिहृदक्रमेण पुनश्च दैत्याभिभवं समीयुः शुम्भो निशुम्भश्च सहोदरौ स्वैः प्रसादितात् पद्मभवात् तपोभिः स्त्रीमात्रवध्यत्वमवाप्य देवान् जित्वा रणे द्यूषतुरैन्द्रलोकम् भ्रष्टश्रियस्ते तु गुरूपदेशाद् हिमाद्रिमाप्तानुनुः सुरास्त्वां तेषां पुरश्चाद्रिसुताभिरासीत् स्नातुं गता स किल देवनद्यां तद्देहकोश त्वमजा प्रजाता यतः प्रसिद्धा खलु कौशिकीति महासरस्वत्यभिधां ददान त्वं राजसी शक्तिरितीर्यसे च
हिमाद्रिशृङ्गेषु मनोहराङ्गी सिंहाधिरूढ मृदुगानलोला श्रोत्राणि नेत्राणि अपि देहभाजां चकर्षिताष्टदशबाहुयुक्त विज्ञाय शुम्भ किल दूतवाक्यात् त्वां मोहनाङ्गीं दयितां चिकीर्षुः त्वदन्तिके प्रेषयति स्म दूतान् एकैकशः स्निग्धवचो विलासान् त्वां प्राप्यते कालिकया समेताम् एकैकशः शुम्भगुणान् प्रभाष्य पत्नी भवस्येति कृतोपदेशाः तत्प्रातिकूल्यात् कुपिता बभूवुः शुम्भाज्ञया धूम्रविलोचनाख्यो रणोद्यतः कालिकया हतोऽभूत् चण्डं च मुण्डं च निहत्य काली त्वत्फालजातद्रुधिरं पपौच चामुण्डिकेति प्रतिता ततः स त्वां रक्तबीजोदयुयुत्सुराप यद्रक्तबिन्दुद्भव रक्तबीजसङ्गैर्जगद्व्याप्तम् अभूदशेषम् ब्रह्मेन्द्रपाश्यादिकदेवशक्तिकोट्योर्रणं चक्रुररातिसङ्घैः तत्सङ्गरं वर्णयितुं न शक्तः सहस्रजिह्वोऽपि पुनः किमन्ये रणेति घोरे विवृताननासा काली स्वजिह्वां खलु चालयन्ति त्वच्छस्त्रकृता किल रक्तबीजरक्तं पपो गर्जनभीतदैत्य त्वया निशुम्भस्य शिरो निकृतं शुम्भस्य तत्कालिकयापि चान्ते अन्ये असुरास्त्वां शिरसा प्रणम्य पातालमापुस्त्वदनुग्रहेण हतेषु देव रिपुषु प्रणम्य त्वां तुष्टुः स्वर्गम् अघु पुनश्च ते पूर्ववद्यज्ञः वीर्हरन्तो भूमौ अवर्षन् जगृषुश्च मर्त्याः मातर्मदीये हृदि सन्ति दम्भ दर्पाभिमानात् असुरा बलिष्ठाः निहत्य तान् देहे अभयं सुखं च त्वमेव माता मम ते नमोऽस्तु सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके गौरी नारायणी नमोऽस्तु ते जय आदिपराशक्ति की जय।